अमृतं संस्कृतं मित्र सरलं सरसं वचः भाषासु महनीयं यत् ज्ञान विज्ञान पोषकम्। अमृतां सरलां सरसां च संस्कृत भाषां समाश्रयन्तः सुधियः समीक्षकाः। वार्तावली कार्यक्रमस्य अभिनवे अंके नमो वाक्पुरस्सरं भवतां स्वागतं समाचर्यमाणा एषा अहमस्मि उपस्थिता लता। भाषासु महनीयं ज्ञान विज्ञान पोषकं च संस्कृतं समाराधयन्तः सुसंस्कृताः सुहृज्जनाः अर्धहोरात्मके संस्कृत संवलिते संस्कृत ज्ञान प्रकाशके च एतस्मिन् कार्यक्रमे भवतां समेषामपि समभिनन्दनं करोमि। स्वीकुर्वन्तु इह मदीयमपि नमनम्। नीतीश, गीर्वाणवाणी सुरभारती संस्कृत भाषा विविध विषयैः अस्ति समलंकृता। आम्, शस्त्रं स्यात् शास्त्रं वा, द्विविधमपि ज्ञानं संस्कृतेन एवास्ति समुद्भूतम्। साम्प्रतं कार्यक्रमस्य समारम्भं कुर्मः अद्यतनं शिक्षा समन्वितं सुभाषितं च प्रस्तुमः। धन्यानामुत्तमं दाक्ष्यं धनानामुत्तमं श्रुतं लाभानां श्रेष्ठमारोग्यं सुखानां तुष्टिरुत्तमा। धन पाने के सभी साधनों में उत्तम साधन दक्षता है। धनों में उत्तम धन शास्त्र ज्ञान है, लाभों में उत्तम लाभ आरोग्य है और सुखों में उत्तम सुख संतोष है। Of all the means of earning wealth, the best means is efficiency. The best wealth among all wealth is knowledge of scriptures. The best benefit among all benefits is health, and the best happiness among all pleasures is contentment. संप्रेरकं सुभाषितं संतोष एव सर्वोत्तम सुखत्वं प्रापयति इति वर्णयन्ति तपस्विभिः चिन्तकैः च समुल्लिखिताः संस्कृतग्रन्थाः। सर्वथा सिद्धम्। अस्तु, कार्यक्रमे अग्रेसरन्तः वयं साम्प्रतं सकले अपि संसारे समाचरितान् संकलितान् च प्रमुख घटनाक्रमान् प्रदर्शयामः। प्रधानमंत्री नरेंद्र मोदी नवदिल्ल्याः भारतमण्डपम् इत्यत्र जनपदन्यायपालिकायाः राष्ट्रियं सम्मेलनम् उद्घाटितवान्। एतदवसरे प्रधानमंत्री भारतस्य उच्चतमन्यायालयस्य स्थापनायाः 75 वर्षाणां पूर्तिमालक्ष्य पत्राचारचिटिकां पणकं च प्रवर्तितवान्। जम्मू कश्मीर विधानसभा निर्वाचनस्य द्वितीयचरणाय अधिसूचना प्रकाशिता। सेप्टेम्बर मासस्य 25तमे दिनाङ्के 68 आसनेषु आयोजयिष्यमाणाय निर्वाचनाय नामाङ्कनपत्रं सकलदलानां प्रत्याशिनः प्रपूरितवन्तः। शत्रूणां षड्यन्त्रं ध्वंसयितुं भारतीय नौसेना समूहे समाविष्टः अभवत् INS अरिघात इति जलपोतः। रक्षामन्त्री राजनाथ सिंहः विशाखापट्टनम् इत्यत्र कृतवान् जलपोतस्य अवतारणम्। चक्रवातः असना इत्याख्यः ओमानदेशं प्रतिवर्धितः। गुजरातस्य कच्छ क्षेत्रे न जातः अधिकदुष्प्रभावः। तत्रैव राज्ये अतिवृष्ट्या अनेकेषु नगरेषु सहस्राधिकग्रामेषु जलमयी स्थितिः। भव्योद्घाटन समारोहेण सममेव पेरिस नगरे सञ्जातः पैरालम्पिक प्रतियोगितायाः समारम्भः। सुमितान्तिलेन भाग्यश्री इत्येतया च भारतीयध्वजवाहकत्वं सम्भालितं। प्रथमं तावत् क्रीडाप्राङ्गणात् बहिः समायोजितः उद्घाटन समारोहः। भारतीय दलपक्षतः तावत् विधीयते सम्यक् एव प्रदर्शनम्। सम्पूर्ण देशे राष्ट्रिय खेल दिवसः परिपालितं गतः। हॉकी इति क्रीडायाः ऐन्द्रजालिकत्वेन प्रथितस्य क्रीडकचरस्य मेजर ध्यानचन्द इत्येतस्य जन्मजयन्तीम् उपलक्ष्य देशे आयोजिताः जाताः अनेके खेलकार्यक्रमाः। लते, संस्कृतं न केवलं भाषा प्रत्युत चिन्तकैः चिन्तितं विज्ञानं हि एतत्। आम्, विशिष्ट ज्ञानेन समन्वितायाः संस्कृत भाषायाः महनीयतां, जीवने संस्कृताध्ययनस्य संस्कृतजपस्य च आवश्यकतां साम्प्रतं भारतेन सममेव सकलः अपि संसारः समनुभवति। समुचितमेव। भवत्याः वक्तव्यम् एतत् साक्षात् साधयदस्ति संस्कृतस्य विशेष प्रसारख्यापकम् अद्यतनं वृत्तविशेषम्। संस्कृतं
न केवलं भारतस्य अपितु विश्वस्य प्राचीनतमासु सर्वोत्कृष्ट वैज्ञानिकभाषासु अन्यतममस्ति। या भाषा देववाणीति कथ्यते। अद्यत्वे इयं भाषा स्वीय वैज्ञानिकता दार्शनिक तत्त्वादि कारणात् विदेशेषु लोकप्रियतां भजते। जर्मनी, कनाडा, संयुक्त राज्य अमेरिका, लिथुवेनिया, क्रोएशिया प्रभृति देशेषु संस्कृतभाषायाः अध्ययनम्, अध्यापनं, शोधश्च सजवमस्ति विवर्धमानम्। वेदोपनिषत्सु अन्यग्रन्थेषु च सन्निहितानि गूढतत्त्वानि अवगन्तुं विदेशेषु एतस्याः भाषायाः अध्ययनाध्यापनं वरीवृध्यमानमस्ति। संस्कृत संबद्ध क्षेत्रेषु आयुर्वेद, योग, मनोचिकित्सादि विषयेषु संस्कृत भाषां च प्रति वैदेशिकानामपि रुचिः वर्धमाना दरीदृश्यते एव। वयं पश्यामः एव यत् प्रधानमन्त्री नरेन्द्र मोदी यत्र कुत्रापि गच्छति तत्र उत वा स्वीये मन की बात इति कार्यक्रमे अपि संस्कृत विषयिणीः वार्ताः प्रायः करोति एव। तावत् प्रधानमन्त्री नरेन्द्र मोदी गत सप्ताहे मन की बात कार्यक्रमे श्रावण मासस्य पूर्णिमातिथौ सम्पूर्ण विश्वे आयोजितस्य विश्व संस्कृत दिवसस्य चर्चां कृतवान्। तेन निगदितं यत् संस्कृतं प्रति जनानां विशेषाकर्षणमस्ति। सहैव प्रधानमन्त्री विशिष्टं ध्वन्यङ्कनमपि श्रावितवान्। मेरे प्यारे देशवासियों, कुछ ही दिन पहले हमने 19 अगस्त को रक्षाबंधन का पर्व मनाया। उसी दिन पूरी दुनिया में विश्व संस्कृत दिवस भी मनाया गया। आज भी देश विदेश में संस्कृत के प्रति लोगों का विशेष लगाव दिखता है। दुनिया के कई देशों में संस्कृत भाषा को लेकर तरह तरह की रिसर्च और प्रयोग हो रहे हैं। आगे की बात करने से पहले मैं आपके लिए एक छोटी सी ऑडियो क्लिप प्ले कर रहा हूँ। सातु दृष्ट्वा नदीतीरे नवामि श्वाकुनान्दना तितीर्षुः शीघ्रगां गङ्गाम् इदं लक्ष्मणमब्रवीत्। प्रधानमन्त्री नरेन्द्र मोदी एतस्मिन् विषये उक्तवान् यत् कथं लिथुवेनिया देशस्य एकस्य आचार्यस्य व्यतिस् विदुनस् इत्यस्य प्रयासैः जनानां कश्चन समूहः नेरिस् नदीं निकषा वेदमन्त्राणां, गीता श्लोकानां च पारायणं कृतवन्तः। साथियों, इस ऑडियो का संबंध यूरोप के एक देश लिथुवेनिया से है। वहां एक प्रोफेसर विदुनस ने एक अनूठा प्रयास किया है और इसे नाम दिया है संस्कृत ऑन द रिवर्स। कुछ लोगों का एक ग्रुप वहां नेरिस रिवर के किनारे जमा हुआ और वहां उन्होंने वेदों और गीता का पाठ किया। यहां ऐसे प्रयास पिछले कुछ वर्षों से निरंतर जारी है। आप भी संस्कृत को आगे बढ़ाने वाले ऐसे प्रयासों को सामने लाते रहिए। एतैः प्रयासैः परिलक्ष्यते यत् संस्कृतं न केवलम् एका भाषा अपितु विज्ञान, चिकित्सा, दर्शनादि विषयाणां भण्डारः अपि अस्ति। विदेशेषु अस्याः भाषायाः संवर्धिता लोकप्रियता प्रमाणीकरोति यत् इयं भाषा आधुनिक विज्ञानाय अपि महत्त्वपूर्णा अस्ति। लोककल्याण भावान्विता इयं संस्कृत भाषा सर्वैः पठनीया, पाठनीया च इत्येव अस्ति अस्मदीया कामना। वार्तावली वृत्तं डीडी न्यूज़। दर्शकाः सुस्पष्टं हि दृष्टवन्तः भवन्तः यत् भारतात् बहिः अपि संस्कृतेन कथं सम्प्रकाशिताः जायमानाः सन्ति संस्कृतप्रियाः। दर्शकाः साम्प्रतम् इतोपि अधिकं मोदमनुभवेयुः भवन्तः एतत् श्रुत्वा यत् लिथुवानिया देशे संस्कृतस्य प्रचारे सविशेषं संलग्नः संस्कृताचार्यः विदुनस्वर्यः अद्य अस्माभिः सह अस्ति। संवादार्थम् अध्यन्तर्जालम् अतिथित्वेन समुपस्थितः।
अद्य अस्मत्समक्षं राजते विशिष्टः कश्चन जनः यः संस्कृतविद्वान् अस्ति तत्र विदेशे नाम लिथुवानिया देशे संस्कृताध्यापनं करोति यं च प्रधानमन्त्री नरेन्द्रमोदी स्वकीये मन की बात इत्याख्ये कार्यक्रमे अपि स्मृतवान् अद्य तेन सह एव अत्र संवादविशेषः मया साध्यते वार्तावल्यां तावत् प्रोफेसर् व्यतिस् विदुनास् इत्येतस्य अहं स्वागतं करोमि नमो नमः महोदय नमो नमः महोदय प्रथमं तु भवतः स्वागतम् अहं वस्तुतः ज्ञातुकामः यत् संस्कृत ऑन द रिवर्स एषः यः प्रकल्पः अस्ति अस्मदीय प्रधानमन्त्रिणा नरेन्द्रमोदिना एतस्मिन् विषये अपि समस्तमपि जगत् ज्ञापितम् अहम् एतस्य वैशिष्ट्यविषये ज्ञातुकामः अथ भवदीयं किं योगदानमस्ति तत्र संस्कृताध्यापनक्रमे नाम लिथुवानिया देशे एतदपि कृपया अत्र विज्ञापयतु I was very honored and surprised when Shri Narendra Modi, Prime Minister of India, mentioned our modest initiative in his talk, and I'm very lucky I was very lucky to watch this. And this initiative we started with our students of Vilnius University, Sanskrit students, my previous students who are already graduated, and nowadays students, we started in 2016. So next year it will be the 10 year we are already making these boatings on the rivers. And usually we, every year, we go on the river Neris on boats, on canoes, and while stopping in the evenings, we are reading Sanskrit texts. Usually we read Vedic texts, Rig Veda in Vedic Sanskrit, and Atharva Veda, and few times we worked on Bhagavad Gita, and this year, while it is the year of Lord Rama in India, we knew this, we decided to read Ramayanam, and we worked on the text from the second Kanda, where the Lord Rama comes to river Ganges and with Lakshmana and Sita, and they cross the river on the boat. This is like Sanskrit on the rivers, you know, it is necessary to make some connections with rivers. And the purpose of this initiative is to make all people who are interested in Sanskrit in Lithuania, and we have people who are interested in Sanskrit and Indian culture. My initiative is a possibility to them as well, to the common people, to read Sanskrit text. We have also now our department at the university is called Institute for Asian and Transcultural Studies, and we have not very big but quite active Indian Studies Center here at our university, and we have a Sanskrit program and some subjects on ancient Indian culture and literature, and this is a part of our curriculum. वस्तुतः भारतीयाः विद्वांसः अथ लिथुवानिया देशस्य ये विद्वांसः वर्तन्ते नाम संस्कृतस्य ते नाम सम्मिल्य किमपि विशिष्टं शोधादिकं कुर्वन्ति वा अथवा संस्कृताध्ययनाध्यापनक्रमे किमपि नूतनं नाम पदक्षेपं तथा विधं किमपि तत्र कुर्वन्ति वा? As a matter of fact, now we have established good relations with Indian scholars. Thanks to our embassy in Delhi and other institutions, and of course Indian institutions, we have relations, and recently Indian scholars became quite interested in this field of research and connections with Lithuania.
A year ago, in October last year, I came to India on the invitation of Lithuanian embassy in Delhi, and I had a series of lections in different academic institutions of India, including Indian International Center, Indira Gandhi National Center for Arts. Everywhere I felt quite, I want to mention that Lithuanians always were interested in this kind of research, and even from the very beginning of the 19th century, this interest started. They were interested, and this interest for Sanskrit is related with some kind of our national identity, like Lithuanians, because it is quite nice legend, not a real fact, but some people are thinking that yes, Sanskrit is the same like the Lithuanian language, and we could speak with Indian people without translator. भवता तत्र संस्कृत लिथुआनिया भाषयोः साम्यविषयः ज्ञापितः। अहं ज्ञातुकामः यत् भवान् कृपया ज्ञापयतु यत् नाम के शब्दाः तथाविधाः सन्ति ये अधिकसाम्यं भजन्ते, नाम पारस्परिकं साम्यम् अधिकं भजन्ते। अतः अहम् एतेन सह एतदपि तत्र ज्ञातुमिच्छामि यत् लोकोक्तयः अपि बह्व्यः भवेयुः यत्र नाम एवमेव साम्यम् अधिकं दृष्टिगतं भवेत्। In Lithuanian, we have dūmas, smoke, in Sanskrit, dūma. And so agnis, the fire, and in Lithuanian ugnis, avis, sheep, the same word, avis, the same word, exactly the same word, and so on. व्यतिस् विदुनास् यद् नाम अस्ति भावत्कं तत्र अपि संस्कृतशब्दः वा? व्यतिनस् व्यतिस् विदुनास् इत्यत्र अपि संस्कृतशब्दः वा? My family name Vidunas is the same root as Sanskrit root vidveti, to know. This is the same root. Yes. Yes, it could be related with Sanskrit, but we need to make some investigations. But my family name is directly Sanskrit, how to say Sanskrit word. When I met Tara Gandhi, you know Tara Gandhi, in Delhi, she looked at my business card and she said, "Oh, why it is Vidunas? I will call you Vyas Vidvan." So Yes. from that time, you probably will understand me. For example, kas tu esi. In Sanskrit, it could be kas tvamasi. Kas tvamasi. You understand? Who are you? And even, the famous Upanishadic sentence, Tat tvamasi. Of course you know. Tat tvamasi. In Lithuanian, it could, I can say, Tat tu esi. Tat tu esi. Tat tvamasi. Almost the same. So, therefore, of course, we have words and phrases, and it is very interesting. And as I mentioned, I published this small white book, and this book was presented by our Foreign Ministry, Gabrielius Landsbergis, again to your Prime Minister, Sri Narendra Modi. And in this book, I put only 108 words as examples, and now we try to publicate with the help of our embassy and Indian academic institutions. We try to make this dictionary to bigger and to include more examples. बहु सम्यक् महोदय। मम अन्तिमः प्रश्नः, भारतस्य या संस्कृतिः अस्ति तत्र लिथुआनिया देशीया या संस्कृतिः अस्ति तयोः मध्ये संस्कृतिगता नाम तत्र समानता का इति अहं ज्ञातुकामः। We have no such
gods like Bhagavan Shiva or Vishnu, but we have, for example, we have the god with of thunder and lightnings. We call it Perkunas, and his image is very the same like the image of the Vedic Indra. There are more such kind of mythological issues which we could compare. Even even nowadays on the roofs of our houses, especially in the rural area, we have such kind of figure with two heads of horses. They are putting on the roof in this manner, like one horse and another horse. And we call them, you know how? Ashvieni. अश्विनी कुमारो अत्र भवता विशिष्य समयः अस्मदर्थं दत्तः तदर्थमहं वार्तावलीपक्षतः तत्र भवते धन्यवादान् ज्ञापयामि महोदय नमो नमः नमो नमः धन्यवादः दिव्या ही संस्कृत भाषा दिव्यम ही संस्कृत ज्ञानम देशकाल परिस्थिति ही समुल्लंघ्य सदैव सर्वान् संप्रेरयति समुचितं हि भाषितं दर्शकाः संप्रेरकं सुखकरं च संस्कृतविचारं श्रुत्वा संस्कृतसङ्गीतेन साम्प्रतं सुखमनुभवन्तु भवन्तः एतदर्थं पश्यन्तु तावत् मधुरस्वरेण सज्जितं कर्णप्रियं च सङ्गीतनिर्झरी इत्येतं प्रभागम् श्रीभगवानुवाच भूय एव महाबाहो शृणु मे परमं वचः यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया न मे विदुः सुरगणाः प्रभवन्न महर्षयः अहमादिर्हि देवानां महर्षीणां च सर्वशः यो मामजमनादिं च वेत्ति लोकमहेश्वरम् असम्मूढः समर्थ्येषु सर्वपापैः प्रमुच्यते बुद्धिर्ज्ञानमसम्मोहः क्षमा सत्यं दमः शमः सुखं दुःखं भवो भावो भयं चाभयमेव च अहिंसा समता तुष्टिस्तपोदानं यशो यशः भवन्ति भावा भूतानां मत्त एव पृथग्विधाः संगीते निमग्नाः संस्कृत संगीत प्रियाः दर्शकाः अद्यतनः कार्यक्रमः कथं हि आसीत् भवतां कृते सम्प्रेरकः रुचिवर्धकः च इति अवश्यं लिखन्तु कार्यक्रमस्य विषये निज विचारान् प्रेषयितुं भवन्तः दूरदर्शने अधोलिखितं संकेतं सन्धारयन्तु अद्यतने कार्यक्रमे च अस्मान् अत्रैव अनुज्ञापयन्तु सुखत्वं च समाश्रयन्तु तावत् चित्ते प्रसन्ने भुवनं प्रसन्नं चित्ते विषण्णे भुवनं विषण्णम् अतोभिलाषो यदि ते सुखे स्यात् चित्तप्रसादे प्रथमं यतस्व नमो नमः अहमात्मा गुडाकेश सर्वभूताशयस्थितः अहमादिश्च मध्यं च भूतानामन्त एव च आदित्यानामहं विष्णुर्ज्योतिषां रविरंशुमान् मरीचिर्मरुतामस्मि नक्षत्राणामहं शशि वेदानां सामवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना रुद्राणां शङ्करश्चास्मि वित्तेषो यक्षरक्षसां वसूनां पावकश्चास्मि मेरुः शिखरिणामहम्